शिवमहिम्ना स्तोत्रम् पुष्पदन्त उवाच महिम्नः पारं ते परमविदुषो यद्य सदृशी सुतुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथा वाच्यः सर्वः स्वमति परिणामावधिगणन् ममापीशः स्तोत्रे हरनिरपवादः परिकरः प्रतीतः पन्थानं तव च महिमा वाङ्मनस्यो तदव्यावृत्यायं चकितमभिदते श्रुतिरपि स कस्य स्तोतव्यः कतिविध गुणः कस्य विषयः पदे त्वार्चीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परमम् अमृतं निर्मितवतः तव ब्रह्मनिकं वागपि सुरगुरोर्विस्मयपदम् मम त्वेनां वाणीं गुणकथं पुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथं बुद्धिर्व्यवसिता तवैश्वर्यं यतज्जगदुदय रक्षा प्रलयकृत् त्रयी वस्तु व्यस्तं त्रिषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरद रमणीयां रमणी व्यहन्तु व्याक्रोशीं विदधत् इहैके जडधियः किमिहा किं कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतैकैश्वर्ये त्वय्यनवसरदुस्थो हतधियः कुतर्कोऽयं काञ्चिन्मुखरयति मोहाय जगतः अजन्मानो लोकः किं वयवन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्यान् भुवनजननेकः परिकरो यतो मन्दास्त्वां प्रत्यमरवर संचेरति मे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदम् अधः पथ्यमिति च रुचीनां वैचित्र्यादृजु कुटिल नानापथजुषाम् नृणामेको गम्यस्त्वमसि पयसमार्णव इव मोक्षः खट्वाङ्गं परशुजिनं भस्मफणिनः कपालं चेति यतत्तव वरद तन्तोपकरणम् सुरास्तां तामृद्धिं ददति तु भवद्भ्रूप्रणीताम् न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलं परस्त्वध्रुवमिदम् परो ध्रुव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽपि तस्मिन् पुरमथन्तैर्विस्मत्तिव सुतुवञ्जिहेमि त्वां न खलु ननु
दृष्टा मुखरता त्वैश्वर्यं यत्राद्यदुपरि विरञ्चिर्हरिददा परिच्छेतुं याता वनलमनलसकन्धवपुषः ततो भक्तिश्रद्धा भरगुणगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनं वैरगतिकरम् दशाशो यद्बाहूनभृत रणकण्डूपरवशान् शिरः पद्मश्रेणिरचित चरणाम्बोरुहबले चिरायास्त्वद्भक्ते त्रिपुरहर विस्फूर्जितमिदम् अमुष्य तत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि तद्धिवसतो विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मय्यतिखला यद्वृद्धिं सुत्राम्नो वरद परमोच्चरैपि सति अधश्चक्रे बाणः परिजनविधेय त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोः न कस्यान्नत्यै भवति शिरस्त्वय्यवनतिः अकाण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रनयन विषं संहृतवतः सकल्माषः कण्ठे तव न कुरुतेन श्रियमहो विकारोऽपि शिलाभ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थो नैव क्वचिदपि सदेवासुरनरे विवर्तन्ते नित्यं जगति जैनो यस्य विशिखः स पश्यन्नीश त्वामित्तर सुरसाधारणं भूत स्मरः स्मर्तव्यात्मा न हि विशिशुपथ्यः परिभवः महीपादाघाताद् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्यत् भुजपरिघरुग्नग्रहगणम् महुर्धोदौस्थ्यं यात्यन्यभृत् जटातडिततटा जगद्रक्षायै त्वं नटसि ननु वामेव विभूता वियद्व्यापी तारागणगुणितसेनोद्रमरुचिः प्रवाहो वाराम्यः पृषतलघु दृष्टः शिरसि ते जगद्दीपाङ्करं जलधिवलयं तेन कृत्तिर्मित्य अनेनैनैवोन्येयं घृतमहिम दिव्यं तव वपुः रथः शोणीयन्ता शतधितिर्गेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शरैति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि विधेयै क्रीड्यन्तो न खलु परतन्त्रः प्रबुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोर् यत्कोणे तस्मिन्नजमुद्हरन्नेत्र कमलम् गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां
रक्षायै त्रिपुरहर जागर्ति जगताम् कृतौ सुप्ते जाग्रत्वमसि फलयोगे कृतमुताम् स्वकर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य कृतशु फलदान प्रतिभुवम् कृतौ श्रद्धावद्दत्वा दृढपरिकरः कर्मसु जनः क्रियदक्षो दक्षः क्रतुपतिरधीशस्तनूभृताम् ऋषीणाम् आर्तिविद्यं शरणद सदस्यः सुरगणः कृतभ्रंशस्त्वत्तः क्रतुफलविधानरसजिनो ध्रुवं कर्तुं श्रद्धा विधुरमविचाराय हि मखा प्रजानाथं नाथ प्रसवं विकं स्वां दुहितरम् गतं रोहितभूताम्रिर्मयिषु मृष्यस्य वपुषा धनुष्पाणिर्यातं दिवमपि सपत्राकृतमहु त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधर्भसः स्वलावण्या शंसा धृतधनुषमहनाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथन् पुष्पायुद्धमपि यदि स्त्रैणं देवीयमनिरत देहाद्घटना तवैति त्वां मग्धा बत वरद मुग्धा यवतयः शंशानेष्वा क्रीडा स्मरहर पिशाचः सहश्चिराश्रिता भस्मालेपः सग्रपी मृगरोटी परिकरः अमाङ्गल्यं शीलं तव भवतु नामैवाखिलम् तथापि स्मृतॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविधमवधायात्मरुतः प्रहस्य रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं हृदय इव निमज्जायामृतमये ददत्यन्तस्तत्त्वं किमपि यस्मिन्नस्तत् किल भवान् त्वमर्कस्त्वं सोमस्त्वम् असि पवनस्त्वं हुतवहस्त्वम् आपस्त्वं व्योम त्वं धनेणात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरम् न विद्मस्तत्त्वं प्रियमिह तु यत्त्वं न भवसि त्रयीं तिस्रो वृत्तिस्त्रिभुवनमतो त्रीनपि सुरा नकाराद्यैर्वर्णैस्त्रिभिरविदतीर्णविकृतिः तुरीयं ते धाम ध्वनिभिरवरुन्धान्मनुभिः समस्तं व्यस्तं त्वां शरणद गृणातोमिति पदम् भवः शर्वो रुद्रः पशुपतिरथोग्रः सहमः तथा भीमेशानाविति यदभिधानमष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रविहितनमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदव दविष्ठाय च नमो नमः शोधिष्ठाय स्मरहर महिष्ठाय च नमः नमो वरिष्ठाय त्रिनयन यविष्ठाय च नमो
नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः। बहररजसे विश्वोत्पत्तौ भवाय नमो नमः। प्रबलतमसे तत्संहारे हराय नमो नमः। जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। कृशपरिणतिचेताः क्लेशवश्यं क्वचेदम् क्वच तव गुणसीमोल्लङ्घिनी शश्वद्गृधिः। इति चकितं मन्दीकृत्य मां भक्तिराधात्वरद। चरणयोस्ते वाक्यपुष्पोहारम्। असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे। सुरतरुवर्षाखालेखनी पत्रमुर्वी। लिखति यदि गृहीत्वा शारदा सर्वकालम्। तदपि तव गुणानामीश पारं न याति। असुरसुरमुनीन्द्रैरर्चितसेन्दुमौले। ग्रथितमहिम्नो निर्गुणस्येश्वरस्य। सकलगणवरिष्ठः पुष्पदन्ताभिधानो। रुचिर्मलघुवृत्तैः स्तोत्रमेतचकार। अहर हर नवज्यं धूर्जटे स्तोत्रम् एतत्पठति। परं भक्त्या शुद्धचित्तः पुमान्यः। स भवति शिवलोके रुद्रतुल्यस्तथात्र। प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च। दीक्षादानं तपस्तीर्थं योगयागादिकः क्रियाः। महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशी। आसमाप्तम् इदं स्तोत्रं पुण्यं गन्धर्वभाषितम्। अनुपम्यं मनोहारि शिवमीश्वरवर्णनम्। महेशान्नापरो देवो महिम्नो नापरास्तुतिः। अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम्। कुसुमदशननामा सर्वगन्धर्वराजः। शिशुशशधरमौले देवदेवस्य दासः। स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात्स्तव। नमिदं काशी दिव्यं महिम्नः। सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुम्। पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेतः। व्रजति शिवसमीपं किन्नरैः स्तूयमानः। स्तवनमिदम् अमोघं पुष्पदन्तप्रणीतम्। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन। स्तोत्रेण किल्बिषहरेण हरप्रियेण। कण्ठस्थितेन पठितेन समाहितेन। सुप्रीतो भवति भूतपतिर्महेशः। इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः। अर्पिता तेन देवेशः प्रीयतां मे सदाशिवः। स्वातत्त्वाङ्ना जनमिचिदृशोऽसि महेश्वरा। यदराशोऽसि महादेवा तदृशया नमो नमः। एककालं त्रिकालं महत्कालं यः पठेन्नरः। सर्वपापं विनिर्मुक्तः शिवलोके महीयते।
ॐ